न्यास। ओम अद्भ्यः शम्भरेदः पृथिव्यैरासास्य क्षमाव्रतादाग्रे तस्य तुष्टावेदाद्धरूपा मे देदान्मत्स्यादेवतमामा जानमग्रे हृदयाय नमः। वेदाहमेदं मूर्खं महान्तमादिद्यवर्णन्दमशः वर्षदादोदमेव मृद्वादिमृदुमेति नान्यः बन्धव्यदेयनाय शीर्षे स्वाहा। ॐ रजापतिरदिक्सर्गे अन्तरजायमानो बहुधा विदाय देध्यदोनिर्मलिधीरास्मिन् हतस्त्रिभुवनानि विश्वा शिखायैव श्रुता। ॐ जो देवेभ्यः आदपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुधाय ब्राह्मये होम्। ॐ रोषं ब्राह्मं जनयन्तु देवा वरेदब्रुवन्न तस्यैवं ब्राह्मणो।